अथ श्रीराम अष्टोत्तरशतनामस्तोत्रम्। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्थः शरणत्राणतत्परः वाली प्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरस् सदा हनुमदाश्रितः कौसलेयः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः सप्ततालप्रभेता च दशग्रीवशिरोहरः जामदग्न्यमहादर्पदलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजं दूषणत्रिशिरोहन्ता त्रिमूर्तेस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः ऋक्षवानरसङ्गाती चित्रकूटसमाश्रयः जयन्तत्राणवरदस् सुमित्रापुत्रसेवितः सर्वदेवाधिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगी महोदारस् सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकपलस् स्मृतसर्वाघनाशनः आदिपुरुषः परमपुरुषः महापुरुष एव च पुण्योदयोदयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृञ्जितवाराशिः सर्वतीर्थमयो हरिः श्यामाङ्गसुन्दरः शूरः पीतवासाधनुर्धरः सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः विभीषणप्रतिष्ठाता सर्वावगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परञ्ज्योतिः परं धाम पराकाशः परात्परः परेशः पारगः पारस् सर्वदेवात्मकः परः। श्रीराम अष्टोत्तरशतं भवतापणिवारकं सम्पत्करं त्रिसन्ध्यासु पठतां भक्तिपूर्वकं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः इति श्रीरामाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।